नमस्ते मित्राणि संभाषण संस्कृतं वार्तावाहिनी संस्कृतकार्यक्रमाय स्वागतं व्याहरामि। मित्राणि अद्य अहं संस्कृतेन एकां कथां श्रावयितुम् इच्छामि। सावधानचित्तेन एतां कथां वयं शृणुमः। संस्कृतसम्भाषणस्य ज्ञानवर्धनाय कथाः अत्यन्त उपयुक्ताः भवन्ति। अतः अहं कथां पठामि, शृण्वन्तु। पूर्वं पाटलीपुत्रनगरे मणिभद्रा नाम्नी काचित् धनिनी आसीत्। कालान्तरे विधिवशात् सा अतीव निर्धना जाता। दारिद्र्येण अत्यन्तं खिन्ना सा प्राणत्यागं करोमि इति निश्चितवती। परन्तु तस्मिन् दिने सा एका स्वप्नं दृष्टवती। स्वप्ने कश्चन साधुः तेन दृष्टः। सः साधुः उक्तवान्, भोः मणिभद्रे, अहं भवत्याः पूर्वजैः सम्पादितः निधिः अस्मि। मम नाम पद्यनिधिः इति। अहं भवत्याः गृहम् आगन्तुम् इच्छामि। प्रातः क्षपणकरूपेण तत्र आगमिष्यामि। भवती दण्डेन मम शिरसि ताडयतु। अहं तदा कनकमयः भूत्वा अक्षय्यः भविष्यामि इति। इत्युक्ते अहं सुवर्णः भविष्यामि इति। अनन्तरं मणिभद्रा जागरिता। अनन्तरदिने प्रातः स्वप्नोक्तरीत्या एकः साधुः, क्षपणकः इत्युक्ते साधुः, गृहम् आगतवान्। मणिभद्रा अपि दण्डेन तं साधुं शिरसि ताडितवती। क्षपणकः कनकमयः भूत्वा भूमौ पतितवान्। मणिभद्रा सर्वं कनकं गृहस्य अन्तः नीतवती। अत्रान्तरे कश्चित् नापितः तत्र आगतवान्। सः प्रवृत्तं सर्वमपि दृष्टवान्। एतद् ज्ञात्वा मणिभद्रा नापितं गृहस्य अन्तः आहूय, मित्र, अत्र इदानीं भवता यद् दृष्टं तद् अन्यत्र कुत्रापि न वक्तव्यम् इति उक्तवती। तस्मै उपायनरूपेण किञ्चित् धनमपि दत्तवती सा। नापितः स्वगृहं गत्वा चिन्तितवान्, साधून् दण्डेन ताडयामः चेत् तेषां कनकमयत्वं सेत्स्यामि इति तु निश्चितम्। अतः अहमपि तथैव करोमि इति। अनन्तरं प्रातःकाले नापितः साधुविहारं गतवान्। तत्रत्यान् सर्वानपि साधून्, भवन्तः अद्य मध्याह्ने भोजनार्थं मम गृहम् आगच्छन्तु इति प्रार्थितवान्। साधवः अङ्गीकृतवन्तः। मध्याह्ने गृहम् आगतवन्तः अपि। नापितः द्वारं पिधाय दण्डेन तेषां शिरसि ताडनम् आरब्धवान्। साधवः भीत्या कोलाहलं कृतवन्तः। कोलाहलं श्रुत्वा राजभटाः आगतवन्तः। ते नापितं न्यायालयं नीतवन्तः। तत्र न्यायाधिकारिणी नापितं पृष्टवती, किमर्थं भवान् साधून् ताडितवान् इति। नापितः मणिभद्रायाः गृहे दृष्टं सर्वमपि उक्तवान्। न्यायाधिकारिणी मणिभद्राम् आहूय तस्याः मुखात् सर्वं वृत्तान्तं ज्ञातवती। अनन्तरं दुराशापीडितं तं नापितं शूलम् आरोपितवती च। मित्राणि, एतादृशरूपेण वयं प्रतिदिनम् एकां कथां कर्णाभ्यां शृण्मः। संस्कृतसम्भाषणे वयं निपुणाः भवामः। अतः संस्कृतसम्भाषणे कौशल्यं प्राप्तुं कथाः अत्यन्त उपयुक्ताः भवन्ति। अतः संभाषणसंस्कृतं वार्तावाहिनी भवतां तत्र पुरतः नूतननूतनः कथाः पठित्वा भवतां भाषाकौशलं वर्धयितुम् इच्छति। वयं सर्वेपि संस्कृतेन भाषमाणाः, संस्कृतेन कथाः उक्त्वा संस्कृतसम्भाषणस्य नित्यव्यावहारिकसम्भाषणस्य वर्धनार्थं नित्यं प्रयतामहे इति उक्त्वा मम वाणीतः विरामं स्वीकरोमि। धन्यवादः। नमस्ते।